ओम अहम इत्यष्टस्य सुक्तस्य वागाम्भृणी ऋषिः चित्सुखात्मकः सर्वगतः परमात्मा द्वितीयाया ऋचो जगति शिष्टानां तिष्ठुप्छन्दादि महात्मपाठे विनियोगा ध्यानम् ओम सिंहस्ताशशिशेखरा मरकटप्रख्यैः चतुर्विभुजैः शङ्खं चक्रः धनुश्चरान्नत्ति नेत्रैस्त्रिभिः शोभिता आमुक्ताङ्गाङ्कणरणतकाञ्चीन नूका दुर्गतिहारिणी भवतु नोल्लसकुल्ला देवी सूक्तम् ॐ रुद्रेभिर्वसुभिश्चराम्यहम् आदित्यैरुतुविश्वदेवै अहं मत्मित्रा वरुणो वा विभर्म्यहम् अहम् इन्द्राग्नि अहम् अश्विनो वा अहं सोमं माहनशं विभर्म्यहम् त्वष्टारमत्पूषणं भगं ददामि अहं ददामिणं हविष्मते रूपाय यजमानाय ते अहं राष्ट्री संगमनी वसूनां चिकित्सु समायज्ञां तां मा देवा विदधु पुरुत्रा पुरिस्थात्रा ऊर्यावयन्तीं मया सुवन्नमत्तियो विपतिया प्रायायीं शृणोति युक्तम् अमन्तवो मां तक्षयन्ते तं सदिद्धं ते वदामि अहमेव स्वयमिदं वदामि दुष्ट देवे ऋतुमानुषेवि कामे तमं कृणोमि ब्रह्माण तं ऋषिं तं सुमेधाम् अहमुद्राय धनुरातनोमि ब्राह्मषे सर्वे अन्धाौ अहं नाय समदमनोम्यहं द्यावा पृथिव्या विवेश अहं स्वेपि धर्मस्य मूर्धनमं योऽप्स्वन्तः समुद्रे ततो तिष्ठे वनविश्वतामुयां वर्ष्मणो स्पृशामि अहमवाति प्रवाभ्याराणा भुवना विश्वा परो दिवापरा एन दिव्यैतावती शंभुः। अतंत्रोक्त देवी सूक्तम। ओ देव्ये महादेव्ये शिवाय सत्तम नमः नमः रुद्राय नेत्रदाय स्मृता रौद्राय नमो नमः गौरी धात्रे नमो नमः ज्योत्स्येन्द्रूपिणी शुभे सत्तम नमः कल्याणप्रदां वृद्धे सिद्धे कुर्मो नमः नैऋत्ये भूतां लक्ष्यं मे शनीते नमो नमः आय दुर्गपाराय साराय सर्वकार्य ख्यात्यै तथैव कृष्णाय धूम्राय नमः अतिसौम्यातिरौद्राय नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठाय देव्यै नमो नमः या देवी सर्वभूते विष्णुमाय शब्द नमस्तस्यै नमस्तस्यै नमो नमः या देवी सर्वभूते रविदे नमस्तस्यै नमस्तस्यै नमः या देवी सर्वभूते बुद्धिरूपेण संस्तास्तस्यै नमस्तस्यै नमो नमः या देवी सर्वभूतिद्रारूपेण संस्था नमस्तस्यै नमो नमः या देवी सर्वभूते रूपेण संस्था नमस्तस्यै नमो नमः या देवी सर्वभूते छायारूपेण संस्था नमस्तस्यै नमो नमः देवी सर्वभूते शक्तिरूपेण संस्था नमस्तस्यै नमो या देवी भूते तृष्णारूपेण संस्था नमस्तस्यै नमो नमः या देवी सर्वभूते शांतिरूपेण संस्था नमस्तस्यै नमो नमः या देवी सर्वभूते जातरूपेण संस्था नमस्तस्यै नमो नमः या देवी सर्वभूते लज्जारूपेण संस्था नमस्तस्यै नमो नमः या देवी सर्वभूते शांतिरूपेण संस्था नमस्तस्यै नमो नमः या देवी सर्वभूते श्रद्धारूपेण नमस्तस्यै नमः या देवी सतेजकान्तरूपेण संस्था नमस्तस्यै नमो नमः या सर्वभूते लक्ष्मीरूपेण संस्था नमस्तस्यै नमो नमः देवी सर्वभूते वृत्तिरूपेण संस्था नमस्तस्यै नमो नमः या देवी सर्वभूते स्मृतिरूपेण संस्था नमस्तस्यै नमो नमः या देवी सर्वभूते दयारूपेण संस्था नमस्तस्यै नमो नमः या देवी सर्वभूते तुष्टिरूपेण संस्था नमस्तस्यै नमो नमः या देवी सर्वभूते मातृरूपेण संस्था नमस्तस्यै नमो नमः या देवी सर्वभूते भ्रांतिरूपेण संस्था नमस्तस्यै नमो नमः इंद्रियाणामधिष्ठात्री भूतानि च अखिलेषु या
भूते सत्तं तस्यैवाब्देभ्यै नमो नमः तिथिरूपेण यन्मे तद्व्यापिष्टा जगत् नमस्तस्यै नमस्तस्यै नमो नमः स्तुता सुरैः पूर्वेष्टसंशया तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नाशेतुरीश्वरी शुभद्राण्यविहन्तु जावदा साम्प्रतं ओक्तैत्तापितैस्माभिरीशा चसुरै नमते या च स्मृता तत्क्षणमेव हन्ति नः सर्वावदो भक्तिविनम्रमूर्तिभिः।